सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। दयानन्द सरस्वतीवर्यः प्रतिदिनं प्रातः नियततया वायुविहारं करोति स्म। कदाचित् सः भ्रमणाय बहिः अगच्छत्। तदवसरे कश्चित् आङ्ग्लाधिकारी अमिलत्। तस्मिन् काले आङ्ग्लानाम् एव प्रशासनं प्रचलति स्म भारते। अधिकारी दयानन्दवर्यम् अभिज्ञातवान्। सः दयानन्दवर्यस्य भारतस्य च उपहासं कर्तुम् इच्छति स्म। तथापि कृत्रिमं विनयं दर्शयन् सः दयानन्दवर्यं प्रणम्य पृष्टवान्, महाभाग, भवान् तु सर्वज्ञः अस्ति। अधुना भारते आङ्ग्लानां भविष्यं कथं स्यात् इति। किञ्चित् विचिन्त्य दयानन्दवर्यः अवदत्, आङ्ग्लानां भविष्यं ज्ञातुं सर्वज्ञत्वं किमपि न आवश्यकम्। सामान्यज्ञानेन एव अहं वदामि, आङ्ग्लानां भविष्यं तु निराशादायकम् अस्ति इति। तत् श्रुत्वा अधिकारी आश्चर्यान्वितः अभवत्। भवान् केन आधारेण एतम् अभिप्रायं प्रकटयति? अधिकारी प्रतिप्रश्नम् अकरोत्। तदा हसता दयानन्दवर्येण उक्तं, प्रतिदिनं प्रातः मया वायुविहारं समाप्य यावत् आगम्यते तावता आङ्ग्लाधिकारिणः आलस्येन उत्थाय जृम्भणं कुर्वन्तः दृश्यन्ते बहुधा। ततः प्रातर्विधिं सुखेन समाप्य जल्पन्तः विहाराय गच्छन्ति। केचन तु प्रातः एव विनोदस्थलं प्राप्य आसन्देषु उपविश्य क्रीडासु मग्नाः भवन्ति। प्रातः जिह्वाचापलवर्धकम् अल्पाहारं सेवमानाः ते मदिराः पिबन्तः मदसुखम् अनुभवन्ति। तदनन्तरम् अपि कार्याणि अकुर्वन्तः पुनः ते निद्राणाः भवन्ति। नान्यत् किमपि क्रियते बहुभिः। अस्य तात्पर्यं भवति यत् आङ्ग्लाः अलसाः जाताः सन्ति इति। अलसानां भविष्यं सदा निराशादायकम् एव भवति ननु इति। सः आङ्ग्लाधिकारी एतत् उत्तरं श्रुत्वा क्षणकालं स्तब्धः। दयानन्दवर्यस्य वचनं वास्तवता द्योतकम् अप्रियसत्यज्ञापकं च आसीत्। अतः कपोले प्रहारः प्राप्तः इव अनुभवः प्राप्तः तेन। तस्मात् सः प्रतिवचनं किमपि अनुक्त्वा मुखम् अवनमय्य मौनेन ततः निर्गतवान्।